वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। अथाश्वलायनो भगवन्तं परमेष्ठिनमुपसमेत्य उवाच अधीहि भगवन् ब्रह्मविद्यां वरिष्ठां सदा सद्भिः सेव्यमानां निगूढाम् यया चिरात् सर्वपापं व्यपोह्य परात् परं पुरुषमुपैति विद्वान्। तस्मै स होवाच पितामहश्च श्रद्धा भक्तिध्यानयोगादवैः न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नाकं निहितं गुहाया विभ्राजते यद्यतयो विशन्ति। वेदान्तविज्ञानसुनिश्चितार्था संन्यासयोगाद्यतयः शुद्धसत्त्वा ते ब्रह्मलोकेषु परान्तकाले परामृताः परिमुच्यन्ति सर्वे। विविक्तदेशे च सुखासनस्थः शुचिः समग्रीव शिरः शरीरः अत्याश्रमस्थ सकलेन्द्रियाणि निरुध्य भक्त्या स्वगुरुं प्रणम्य हृत्पुण्डरीकं विरजं विशुद्धं विचिन्त्य मध्ये विशदं विशोकम् अचिन्त्यमव्यक्तमनन्तरूपं शिवं प्रशान्तममृतं ब्रह्मयोनिं तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते अनाय। अथाश्वलायनो भगवन्तं परमेष्ठिनमुपसमेत्य उवाच अधीहि भगवन् ब्रह्मविद्यां वरिष्ठां सदा सद्भिः सेव्यमानानि गूढाम् यया चिरात् सर्वपापं व्यपोह्य परात् परं पुरुषमुपैति विद्वान्। तस्मै स होवाच पितामहश्च श्रद्धा भक्तिध्यानयोगादवैः न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नाकं निहितं गुहाया विभ्राजते यद्यतयो विशन्ति। वेदान्तविज्ञानसुनिश्चितार्था संन्यासयोगाद्यतयः शुद्धसत्त्वा ते ब्रह्मलोकेषु परान्तकाले परामृताः परिमुच्यन्ति सर्वे। विविक्तदेशे च सुखासनस्थः शुचिः समग्रीव शिरः शरीरः अत्याश्रमस्थ सकलेन्द्रियाणि निरुध्य भक्त्या स्वगुरुं प्रणम्य हृत्पुण्डरीकं विरजं विशुद्धं विचिन्त्य मध्ये विशदं विशोकम् अचिन्त्यमव्यक्तमनन्तरूपं शिवं प्रशान्तममृतं ब्रह्मयोनिं तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते अनाय। अथाश्वलायनो भगवन्तं परमेष्ठिनमुपसमेत्य उवाच अधीहि भगवन् ब्रह्मविद्यां वरिष्ठां सदा सद्भिः सेव्यमानानि गूढाम् यया चिरात् सर्वपापं व्यपोह्य परात् परं
पुरुषमुपैति विद्वान् तस्मै स होवाच पितामहश्च श्रद्धा भक्ति ध्यानयोगादवैः न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नाकं निहितं गुहाया विभ्राजते यद्यतयो विशन्ति वेदान्त विज्ञान सुनिश्चितार्था संन्यासयोगाद्यतयः शुद्धसत्त्वा ते ब्रह्मलोकेषु परान्तकाले परामृताः परिमुच्यन्ति सर्वे विविक्तदेशे च सुखासनस्थः शुचिः समग्रीव शिरः शरीरः अत्याश्रमस्थ सकलेन्द्रियाणि निरुध्य भक्त्या स्वगुरुं प्रणम्य हृत्पुण्डरीकं विरजं विशुद्धं विचिन्त्य मध्ये विशदं विशोकम् अचिन्त्यमव्यक्तमनन्तरूपं शिवं प्रशान्तममृतं ब्रह्मयोनिं तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते अनाय अथाश्वरायनो भगवन्तं परमेष्ठिनमुपसमेत्य उवाच अधीहि भगवन् ब्रह्मविद्यां वरिष्ठां सदा सद्धि सेव्यमानानि गूढा यया चिरात् सर्वपापं व्यपोह्य परात् परं पुरुषमुपैति विद्वान् तस्मै स होवाच पितामहश्च श्रद्धा भक्ति ध्यानयोगादवैः न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नाकं निहितं गुहाया विभ्राजते यद्यतयो विशन्ति वेदान्त विज्ञान सुनिश्चितार्था संन्यासयोगाद्यतयः शुद्धसत्त्वा ते ब्रह्मलोकेषु परान्तकाले परामृताः परिमुच्यन्ति सर्वे विविक्तदेशे च सुखासनस्थः शुचिः समग्रीव शिरः शरीरः अत्याश्रमस्थ सकलेन्द्रियाणि निरुध्य भक्त्या स्वगुरुं प्रणम्य हृत्पुण्डरीकं विरजं विशुद्धं विचिन्त्य मध्ये विशदं विशोकम् अचिन्त्यमव्यक्तमनन्तरूपं शिवं प्रशान्तममृतं ब्रह्मयोनिं तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते अनाय अथाश्वरायनो भगवन्तं परमेष्ठिनमुपसमेत्य उवाच अधीहि भगवन् ब्रह्मविद्यां वरिष्ठां सदा सद्धि सेव्यमानानि गूढा यया चिरात् सर्वपापं व्यपोह्य परात् परं पुरुषमुपैति विद्वान् तस्मै स होवाच पितामहश्च श्रद्धा भक्ति ध्यानयोगादवैः न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नाकं निहितं गुहाया विभ्राजते यद्यतयो विशन्ति वेदान्त विज्ञान सुनिश्चितार्था संन्यासयोगाद्यतयः शुद्धसत्त्वा ते ब्रह्मलोकेषु परान्तकाले परामृताः परिमुच्यन्ति
परिमुच्यन्ति सर्वे विविक्तदेशे च सुखासनस्थः शुचिः समग्रीव शिरः शरीरः अत्याश्रमस्थ सकलेन्द्रियाणि निरुध्य भक्त्या स्वगुरुं प्रणम्य हृत्पुण्डरीकं विरजं विशुद्धं विचिन्त्य मध्ये विशदं विशोकम् अचिन्त्यमव्यक्तमनन्तरूपं शिवं प्रशान्तममृतं ब्रह्मयोनिं तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते अनाय अथाश्वरायनो भगवन्तं परमेष्ठिनमुपसमेत्य उवाच अधीहि भगवन् ब्रह्मविद्यां वरिष्ठां सदा सद्भिः सेव्यमानानि गूढा यया चिरात् सर्वपापं व्यपोह्य परात् परं पुरुषमुपैति विद्वान् तस्मै सा होवाच पितामहश्च श्रद्धा भक्तिध्यानयोगादवैः न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नाकं निहितं गुहाया विभ्राजते यद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्था संन्यासयोगाद्यतयः शुद्धसत्त्वा ते ब्रह्मलोकेषु परान्तकाले परामृताः परिमुच्यन्ति सर्वे विविक्तदेशे च सुखासनस्थः शुचिः समग्रीव शिरः शरीरः अत्याश्रमस्थ सकलेन्द्रियाणि निरुध्य भक्त्या स्वगुरुं प्रणम्य हृत्पुण्डरीकं विरजं विशुद्धं विचिन्त्य मध्ये विशदं विशोकम् अचिन्त्यमव्यक्तमनन्तरूपं शिवं प्रशान्तममृतं ब्रह्मयोनिं तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते अनाय अथाश्वरायनो भगवन्तं परमेष्ठिनमुपसमेत्य उवाच अधीहि भगवन् ब्रह्मविद्यां वरिष्ठां सदा सद्भिः सेव्यमानानि गूढा यया चिरात् सर्वपापं व्यपोह्य परात् परं पुरुषमुपैति विद्वान् तस्मै सा होवाच पितामहश्च श्रद्धा भक्तिध्यानयोगादवैः न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नाकं निहितं गुहाया विभ्राजते यद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्था संन्यासयोगाद्यतयः शुद्धसत्त्वा ते ब्रह्मलोकेषु परान्तकाले परामृताः परिमुच्यन्ति सर्वे विविक्तदेशे च सुखासनस्थः शुचिः समग्रीव शिरः शरीरः अत्याश्रमस्थ सकलेन्द्रियाणि निरुध्य भक्त्या स्वगुरुं प्रणम्य हृत्पुण्डरीकं विरजं विशुद्धं विचिन्त्य मध्ये विशदं विशोकम् अचिन्त्यमव्यक्तमनन्तरूपं शिवं प्रशान्तममृतं ब्रह्मयोनिं
तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय अथाश्वलायनो भगवन्तं परमेष्ठिनमुपसमेत्य उवाच अधीहि भगवन् ब्रह्मविद्यां वरिष्ठां सदा सद्भिः सेव्यमानानि गूढा यया चिरात् सर्वपापं व्यपोह्य परात् परं पुरुषमुपैति विद्वान् तस्मै स होवाच पितामहश्च श्रद्धा भक्तिध्यानयोगादवैः न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नाकं निहितं गुहाया विभ्राजते यद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्था संन्यासयोगाद्यतयः शुद्धसत्त्वा ते ब्रह्मलोकेषु परान्तकाले परामृताः परिमुच्यन्ति सर्वे विविक्तदेशे च सुखासनस्थः शुचिः समग्रीव शिरः शरीरः अत्याश्रमस्थ सकलेन्द्रियाणि निरुध्य भक्त्या स्वगुरुं प्रणम्य हृत्पुण्डरीकं विरजं विशुद्धं विचिन्त्य मध्ये विशदं विशोकम् अचिन्त्यमव्यक्तमनन्तरूपं शिवं प्रशान्तममृतं ब्रह्मयोनिं तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय अथाश्वलायनो भगवन्तं परमेष्ठिनमुपसमेत्य उवाच अधीहि भगवन् ब्रह्मविद्यां वरिष्ठां सदा सद्भिः सेव्यमानानि गूढा यया चिरात् सर्वपापं व्यपोह्य परात् परं पुरुषमुपैति विद्वान् तस्मै स होवाच पितामहश्रद्धा भक्तिध्यानयोगादवैः न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशु परेण नाकन्निहितं गुहाया विभ्राजते यद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्था संन्यासयोगाद्यतया शुद्धसत्त्वा ते ब्रह्मलोकेषु परान्तकाले परामृताः परिमुच्यन्ति सर्वे विविक्तदेशे च सुखासनस्थः शुचिः समग्रीव शिरः शरीरः अत्याश्रमस्थ सकलेन्द्रियाणि निरुध्य भक्त्या स्वगुरुं प्रणम्य हृत्पुण्डरीकं विरजं विशुद्धं विचिन्त्य मध्ये विशदं विशोकम् अचिन्त्यमव्यक्तमनन्तरूपं शिवं प्रशान्तममृतं ब्रह्मयोनिम् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय